Namaskaram. Let us continue to seek the blessings of Goddess Adi Parashakti by chanting the divine verses of Adi Shankaracharya's Saundarya Lahari. Today, we will be chanting shlokams number 87 and 88. This is episode number 44. Please join me. हिमानि हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमति सृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रम् इह किम्। पदं ते कीर्तीनाम् प्रपदमपदं देवि विपदाम् कथं नीतं सद्भिः कठिनकमठी कर्परतुलाम् कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदिदयमानेन मनसा।